श्रीगुरुभ्यो नमः। तृतीयाध्यायः आरभ्यते। तदन्तरप्रतिपत्त्यधिकरणम् इति आरम्भे तदन्तरप्रतिपत्तौ रंहति सम्परिष्वक्तः प्रश्ननिरूपणाभ्यां सूत्रम्। द्वितीये अध्याये स्मृतिन्यायविरोधो वेदान्तविहिते ब्रह्मदर्शने परिहृतः। स्मृतिविरोधः परिहृतः, न्यायविरोधश्च परिहृतः। परपक्षाणां च अनपेक्षत्वं प्रपञ्चितम्। परपक्षाणां वैशेषिक सांख्य बौद्ध जैनादिपक्षाणां मुमुक्षोः अनपेक्षत्वं, मुमुक्षोः ते पक्षाः नापेक्ष्यन्ते इति निरूपितम्। श्रुतिविप्रतिषेधश्च परिहृतः। सृष्ट्यादिश्रुतीनां परस्परविरोधश्च परिहृतः। अत्र च अस्मिन् अध्याये जीवव्यतिरिक्तानि तत्त्वानि जीवोपकरणानि ब्रह्मणो जायन्ते इत्युक्तम्। तत्रैव अग्रे अन्ते जीवव्यतिरिक्तानि तत्त्वानि, जीवव्यतिरिक्तानि तत्त्वानि इत्युक्ते प्राणः इन्द्रियाणि च प्रायेण तानि जीवोपकरणानि भवन्ति। जीवस्य कृते उपकरणानि भवन्ति, भोगसाधनानि भवन्ति, तानि ब्रह्मणो जायन्ते इत्युक्तं, तदपि निरूपितम्। अथ इदानीम् अस्मिन् अध्याये उपकरणोपहितस्य जीवस्य संसारगतिप्रकारः, तदवस्थान्तराणि, ब्रह्मसतत्वं, विद्याभेदाभेदौ, गुणोपसंहार अनुपसंहारौ, सम्यक्दर्शनात् पुरुषार्थसिद्धिः, सम्यक्दर्शन उपायविधिप्रभेदः, मुक्तिफल अनियमश्च इत्येतदर्थजातं तृतीये अध्याये निरूपयिष्यते इति प्रमेयस्य प्रतिज्ञा। इदानीं किं निरूप्यते? उपकरणोपहितस्य, उपकरणानि निरूपितानि, जीवस्य उपाधिभूतानि उपकरणानि निरूपितानि। तेषु निरूपितेषु तदुपहितस्य, उपकरणैः उपहितस्य जीवस्य संसारगतिः निरूपयितुं शक्यते इदानीं। यतोहि केवलस्य जीवस्य स्वरूपेण गत्यागतिः न सम्भवतः, उपाधिमादाय वक्तव्यम्। उपाधिश्च इदानीं निरूपितः, तस्मात् इदानीं तदादाय संसारगतिः, लोकान्तरगतिः, पुनः ततः आगतिः, एतत् सर्वं निरूपयितुं शक्यते इति। एवं तदवस्थान्तराणि, अवस्थान्तरं जीवस्य अवस्थान्तराणि, अन्याः अवस्थाः, नाम मरणानन्तरं लोकान्तरगतिरित्यपि अवस्था एव, परन्तु जीवद्दशायां याः अवस्थाः जाग्रत्स्वप्नसुषुप्तयः ताः निरूप्यन्ते, जाग्रत्स्वप्नसुषुप्तयः निरूप्यन्ते। अनन्तरं ब्रह्मसतत्वं, ब्रह्मसतत्वं नाम ब्रह्मतत्त्वम् इत्यर्थः। ब्रह्मणः नाम तुरीयं तत्त्वं, तुरीयं अवस्थात्रयं निरूप्य तदतीतं यत् स्वरूपं तदेव ब्रह्मतत्त्वं, निर्गुणं स्वरूपं तन्निरूप्यते। विद्याभेदाभेदौ, गुणोपसंहार अनुपसंहारौ, एतद्वयं निरूप्यते। विद्या इत्यनेन उपासनं। जैमिनीये कर्मणां भेदो वा अभेदो वा इति, केषां कर्मणां कथं भेदः चिन्तनीयः, कथम् अभेदः चिन्तनीयः इति विषये द्वितीयाध्याये निरूपणमस्ति। अत्र इदानीं तृतीयाध्याये विद्यायाः भेदाभेदौ चिन्त्यते। विद्या इत्यनेन उपासनम्, एकमेव उपासनं वा इदम् इत्युक्ते अन्यासु शाखासु यदा दृश्यते तर्हि एकमेव उपासनम् उच्यते वा, भिन्नम् उपासनं वा इत्यादि विचारः विद्याभेदाभेदचिन्ता इति क्रियते। अनन्तरं गुणोपसंहार अनुपसंहारो, गुणाः इत्युक्ते अङ्गानि, एकत्र उपासनस्य यानि अङ्गानि पठितानि तानि अन्यत्रापि योजनीयानि वा न वा इति विचारः। गुणोपसंहार अनुपसंहारो, सम्यक्दर्शनात् पुरुषार्थसिद्धिः इत्येतत्, तत्त्वज्ञानेन मोक्षसिद्ध्यति इत्ययं विषयः। सम्यक्दर्शन उपायविधिप्रभेदः, सम्यक्दर्शन उपायः श्रवणमनन निधिध्यासनादि अन्तरङ्गसाधनानि एवं बहिरङ्गसाधनानि, तत्सर्वं निरूप्यते। मुक्तिफल अनियमः, मुक्तिफल अनियमः इत्युक्ते तारतम्याभावः। अनियमशब्देन अत्र तारतम्याभावः उच्यते। तदेकस्मिन् अधिकरणे विचारितमस्ति। मुक्तिफले, मुक्तिरूपे फले तारतम्यं नास्ति, मोक्षस्तु एकरूपः इत्येतत् निरूप्यते।
इत्येतदर्थजातम् इतोपि किञ्चित् मध्ये भवति एतादृशं प्रमेयजातं तृतीये अध्याये निरूपयिष्यते प्रसङ्गागतं च किमप्यन्यत् प्रसङ्गादन्यदपि किमपि मध्ये मध्ये भविष्यत्येव एतत् सर्वं निरूप्यते तदा तत्रैव स्पष्टीभवति भो तदा अधिकरणमस्ति एवं मुक्तिफलानियमः इति सूत्रकारेण प्रयुक्तम् अर्थस्तु लभ्यते तत्र नियमो नाम व्यवस्था कदेव कथं तारतम्यम् इत्यर्थे आगच्छति इत्युक्ते नियमो नाम व्यवस्था किल तर्हि अन्ये दार्शनिकाः बहवः व्यवस्थां वदन्ति मोक्षे एतादृशानि साधनानि अनुष्ठाय यः मोक्षं प्राप्नोति तस्य एतादृशो मोक्षः अन्यस्य अन्यादृशो मोक्षः इत्यादिरूपेण व्यवस्थां वदन्ति नियमं वदन्ति नियमं वदन्ति सः नियमो नास्ति इत्यस्य पर्यवसानं कुत्र तारतम्यं नास्ति इत्यर्थः मोक्षस्य ऐकरूप्यं बहवः न स्वीकुर्वन्ति नैयायिकादयस्तु स्वीकुर्वन्ति अन्ये केचन न स्वीकुर्वन्ति अतः तान् खण्डयित्वा श्रुतिविरुद्धं तत् इत्युक्त्वा मोक्षफलस्य मोक्षरूपस्य फलस्य एकरूपतां निरूपयन्ति सूत्रकारेण किमर्थं तादृशं पदं प्रयुक्तम् इत्यादिकं तत्रैव पश्यामः तत्र प्रथमे पादे अस्मिन् पादे पादे पञ्चाग्निविद्याम् आश्रित्य संसारगतिप्रभेदः प्रदर्श्यते वैराग्यहेतोः छान्दोग्ये बृहदारण्यके च उभयत्रापि वर्तते पञ्चाग्निविद्या इत्येकम् उपासनं कश्चन उपासनप्रकारः तस्य उपासनप्रकारस्य निरूपणाय इदानीम् आरम्भो न परन्तु तदुपासनम् आदाय अन्यत् किञ्चित् निरूप्यते पञ्चाग्निविद्याम् आश्रित्य संसारगतिप्रभेदः संसारगतिः गतिः इत्युक्ते इतः लोकान्तरगतिः पुनः आगतिः द्वयमपि उच्यते तस्य कश्चन विशेषः अत्र चिन्त्यते वैराग्यहेतोः किमर्थम् इदं विचार्यते इदानीम् इत्युक्ते वैराग्याय कथम् एतत् ज्ञायते इत्युक्ते तस्मात् जुगुप्सेत इति च अन्ते श्रवणात् तत्रैव छान्दोग्ये अन्ते एतत् सर्वम् उक्त्वा तस्मात् जुगुप्सेत संसारात् वैराग्यं प्राप्तव्यं तत्र जुगुप्सा कर्तव्या इति अस्ति अन्ते तर्हि अन्ततो गत्वा तस्य तात्पर्यं वैराग्यप्रदर्शने एव वैराग्यप्रदर्शनं नाम वैराग्यसाधनाय उपायः प्रदर्श्यते चिन्तनविशेषेण तद् भवति उपासनायाः फलमेव वैराग्यमित्यपि न पञ्चाग्निविद्या इत्येकम् उपासनं तस्य फलं तु ब्रह्मलोकप्राप्तिरेव परन्तु तत्सम्बन्धितया पञ्चाग्निविद्यां पुरस्कृत्य केवलं तदेव तदुपासनम् उक्त्वा अग्रे गच्छति इति न तत्सम्बन्धितया अन्यदपि किञ्चित् निरूप्यते तस्य सर्वस्य निरूपणस्य फलं किम् इत्युक्ते अत्र विवेकशालिभिः वैराग्यं प्राप्तव्यम् एतद्विचारेण इत्येतदर्थमेव अत एव अयं वैराग्यपादः इति च उच्यते अयं प्रथमः पादः वैराग्यपादः आहत्य पश्यामश्चेत् साधनाध्यायः इति व्यवहारः तृतीयः अध्यायः साधनाध्यायः इत्युच्यते कः अभिप्रायः इत्युक्ते मोक्षस्य साधनं निरूप्यते इति न मन्तव्यं ज्ञानस्य साधनं निरूप्यते मोक्षसाधनीभूतस्य ज्ञानस्य तत्त्वज्ञानस्य यानि साधनानि तत्रापि अन्तरङ्गसाधनानि बहिरङ्गसाधनानि च निरूप्यन्ते तत्र वैराग्यमपि एकं साधनं भवति वैराग्यं विना तत्त्वज्ञानं न जायते परोक्षमेव भवति अपरोक्षं तु न भवति यादृशं तत्त्वज्ञानं मोक्षसाधनं तन्न भवति परोक्षमेव स्यात् अतः वैराग्यम् अपि साधनमेव विवेकोऽपि तथैव ब्रह्मस्वरूपविषये विवेकः तदर्थमपि अधिकरणं विशिष्य वर्तते एतावत्पर्यन्तं नैव निरूपितं सिद्धवत्कृत्य गतं ब्रह्मस्वरूपं निर्गुणं वा सगुणं वा इति विचारितं वा एतावत्पर्यन्तं ब्रह्मणः वास्तविकं स्वरूपं निर्गुणं वा सगुणं वा इति एकम् अधिकरणम् आगतं वा न आगतं नैव आगतं तत् प्रसिद्धं वर्तते पारमार्थिकं निर्गुणं स्वरूपम् इति प्रसिद्धं वर्तते तद् आदाय अधिकरणानि प्रवर्तितानि परमात्मा उच्यते वा न वा इति प्रथमाध्याये बहुषु अधिकरणेषु अनेन वाक्येन परमात्मा उच्यते वा न वा अथवा अर्थान्तरं वा इति विचारः कृतः सः विचारः परमात्मनः वास्तविकं स्वरूपं किमिति विचारो न
तत्र आरम्भे शास्त्रस्य विषयः कः इति निरूपणसन्दर्भे ब्रह्मशब्दप्रयोगादेव निर्गुणं ब्रह्मविषयः इति अवगम्यते इति सिद्धवत्कृत्या एव यतः ब्रह्मशब्दप्रयोगो वर्तते इति एतावन्मात्रेण निश्चयो न भवति। श्रुतिस्तु यदि तद्विरुद्धा दृश्येत तर्हि केवलं शब्दस्वभावमादाय किञ्चित् पदस्य प्रवृत्तिनिमित्तमादाय अस्माभिः सर्वथा पदार्थस्वरूपं निर्णेतुं न शक्यते। कुतः लक्षणया प्रयोगो वा न वा इत्यादिकं पुनः आलोचनीयमेव इत्यतः पदस्वरूपम् आदाय सम्भावना भवति तावदेव। पदस्य अवयवार्थं पश्यामश्चेत् अन्यदपि अन्यदपि प्रथमसूत्रवर्णनकाले विचारस्य यतः विधानं क्रियते ब्रह्मविचारस्य तस्मादेव अद्वितीयत्वं लभ्यते इत्यपि सूचनं। भोः एतत् सर्वमपि सूचनं, सूचकमेव इति वा? सूचकमेव सर्वत्र सर्वमस्तु, सर्वं सूचकमेव लभ्यते, निर्णयस्तु न भवति। निर्णयः कर्तव्यश्चेत् तत्पराणि वाक्यानि आदाय विचारः कर्तव्यः। अतः सगुणं वास्तविकं वा निर्गुणं वास्तविकं वा इति उभयलिङ्गाधिकरणम् इत्येकम् अधिकरणं दीर्घम् अधिकरणम् आगमिष्यति। एवञ्च एते सर्वे विचाराः अवशिष्टाः वर्तन्ते। अतः एव मया सर्वदा उच्यते सूत्रकारस्य क्रमः अन्यः। सूत्रकारः क्रमेण अद्वैततत्त्वं प्रति आगच्छन् वर्तते इदानीं तावदेव। अतः इदं साधनपादः इति साधनाध्यायः इति अध्यायस्य इदं क्रियते। आत्माने द्रष्टव्यः इति विधिमूलकम् इदं शास्त्रम् इति उक्त्वा तेन विधिना विचारः कर्तव्यत्वेन बोध्यते वा न वा इति संशयः। तदनन्तरं बोध्यते इति वक्तव्यं चेत् विषयादिकमपि निरूपणीयं। तत्र आत्मशब्देन द्वितीयः आत्मा उच्यते वा नोच्यते इति उत अन्यः सद्वितीयः उच्यते वा इति तत्र विचारितं खलु विचारितं वा? सोऽपि विचारः एतादृश अन्यस्मिन् अधिकरणे चिन्तितस्य विचारस्य अपेक्षानुसारेण अवलोकनमात्रं। तद्विचाराय तद् अधिकरणं न आगतम्। भवान् एतावदेव चिन्तयतु, आत्मा निर्गुणो वा सगुणो वा इति इदानीं सन्दिह्य निर्णीयते इति अस्ति वा कुत्रचित्? इदं विषये अत्र इदं विषयवाक्यम्। अत्र सन्देहः, अनेन सगुणः आत्मा प्रतिपाद्यते उत निर्गुणः परमात्मा, अपरमात्मनः वास्तविकं स्वरूपं किम् इत्यत्र विचार्यते। किं तावत् प्राप्तं? सगुणमिति प्राप्तम् एवमस्ति वा? एवं किमपि अधिकरणमस्ति वा? एतावत्पर्यन्तं नास्ति। तदेव अन्यत् सर्वम् अन्यत्र सिद्धं स्वीकृत्य, यथा इदमपि अध्यासोऽपि कथं निरूपितः तद्गुणसारत्वात् इत्यादि अधिकरणेन अध्यासः वर्ण्यते। अग्रे अध्यासः अन्यत्र वक्ष्यमाणम् अध्यासमादाय उपोद्घातरूपेण अध्यासः वर्णितः भगवत्पादैः। सः अध्यासस्य विचाराय आगतं न अधिकरणं वा तद् अध्यासः उपोद्घातसङ्गत्या इत्यस्य अर्थः कः? अन्यत्र सिद्धं तत् अन्यत्र साधयिष्यते, तत् आरम्भे शास्त्रोपयोगितया स्मार्यते, तदर्थं सा चिन्ता प्रवृत्ता इति न। तदेव एवञ्च अधिकरणरीत्या अन्यत्रैव तद् भविष्यति। इदानीम् इदमपि अत्र प्रथमे पादे प्रथमपादस्तु वैराग्यपादः। वैराग्यम् इति तु प्रकृष्टं साधनम् अन्येषां साधनानां मध्ये। वैराग्यस्य कृते वैराग्यहेतोः संसारगतिप्रभेदः प्रदर्श्यते इति। तस्मात् तज्जुगुप्सेता इति अन्ते श्रुतावेव अन्ते तस्मात् तज्जुगुप्सेता इति वाक्यं वर्तते। अनेन इदं ज्ञायते। एतावतापि अस्य वैराग्यपादस्य नाम एवं न मन्तव्यम्, अस्य वैराग्यपादः इति यः वर्तते तस्य पुनः पुनः पठनेन वैराग्यं भवति इति एवम् अभिप्रायो न। तथा न। शारीरकमीमांसाशास्त्रं तु वैराग्यजननाय आगतं न, साक्षात् तदर्थं न, न्यायव्युत्पादनार्थमेव। तर्हि अस्मिन् पादे संसारगतिप्रभेदप्रतिपादकानां श्रुतिवाक्यानां तात्पर्यनिर्णयाय ये न्यायाः प्रदर्शिताः, तान् न्यायान् आदाय तानि वाक्यानि विचारणीयानि स्वयमेव। तद्विचारेण संसारस्वरूपं परिचिन्तनीयम्। एवं यदा परिचिन्तनं क्रियते तदा नूनं वैराग्यं भविष्यति इत्याशयः।
तस्य साक्षात् अस्य एतेषाम् अधिकरणानां पठनेन वैराग्यं भवति एवं न। अधिकरणानां पठनं तु श्रुतितात्पर्यनिर्णयाय एव। अधिकरण आरम्भस्य उद्देश्यं श्रुतितात्पर्यनिर्णयः इत्येव, वैराग्यं जननीयमिति न। श्रुतितात्पर्यनिर्णयः इत्यपि न वस्तुगत्या, तदर्थं न्यायव्युत्पादनं। न्यायव्युत्पादिते श्रुतितात्पर्यनिर्णयो भवति। निर्णीतं तात्पर्यमादाय स्वयं विचारणीयं, कीदृशः मम अग्रे गतिः कीदृशी, अयं विचारणीयम्। अस्मिन् पुरोदृश्यमाने प्रपञ्चे प्रायेण अस्य स्वभावः अस्माभिः ज्ञातः वर्तते। अन्यत्र किं वर्तते इति प्रायेण पुरोदृश्यमानस्य प्रपञ्चस्य स्वभावस्तु ज्ञातः। एतत् सम्बन्धितया मम जीवनं कीदृशम् इति तु सामान्यतः अस्माभिः ऊहितुं शक्यते। तत्र विचार्यमाणे तथा किमपि वैराग्यस्य कारणं नास्ति, अस्तु अयं प्रपञ्चः कथञ्चित् अनुवर्तताम् इत्यपि बुद्धिर्भवति। परन्तु एतावता न ब्रह्माण्डस्य स्वरूपं न निर्णीतं त्वया, इतोपि बहु वर्तते। अस्मिन् स्थूलशरीरे पतिते मम का गतिर्भविष्यति, एतत् सर्वम् आलोच्य लोकान्तरगत्यागत्यादीनां स्वभावं, प्रपञ्चस्य ब्रह्माण्डस्य पूर्णस्य संसारस्य स्वरूपं, कर्मानुसारिणी गतिः, एतत् सर्वं यदा परिचिन्तयति तेन संसारे जिहासः भविष्यति इत्येव। तदर्थं संसारगति प्रभेद प्रदर्श्यते वैराग्यहेतुः। एकया रीत्या पश्यामश्चेत् इदं तत्र वैराग्यजननाय उच्यते इति कथनेन सर्वोऽपि अर्थवादः इत्येव भविष्यति। अर्थवादः इति कथने विरोधोऽपि नास्ति, अर्थवादः इत्येव उच्यताम्। परन्तु अर्थवादः इत्येतावता सर्वोऽपि गुणवादः इति न, भूतार्थवादः। गुणवादः भूतार्थवादः इति भेदः वर्तते। गुणवादो नाम अविद्यमानस्य कथनं, भूतार्थवादो नाम विद्यमानस्य कथनं। देवताविग्रहादीनां यथा उच्यते खलु, तद्वत् देवताधिकरणन्यायेन विद्यमानस्यैव अयमर्थवादः। अन्यथा केवलं वैराग्यं भवतु इति कृत्वा वैराग्यं कदा भविष्यति? इयं संसारगतिः व्यावहारिकी चेदेव, प्रातिभासिकी चेत् किमर्थं वैराग्यं? प्रातिभासिकी चेत् केवलं कथारूपेण पञ्चतन्त्रकथावदेव सर्वम् उच्यते चेत् वैराग्यस्य अपेक्षा नास्ति, केवलं वञ्चनमित्येव स्यात्। तथा न, या इयं कर्मानुसारिणी लोकान्तरगतिः स्वर्गनरकादिगमनं यदुच्यते तद् व्यावहारिकं, प्रातिभासिकं न। व्यावहारिकमिति यदा ज्ञायते तथा भविष्यत्येव इति, भविष्यत्येव इति यः जानाति तस्य वैराग्यं प्राप्तुम् अवकाशः अस्ति, तावदेव। जीवो मुख्यप्राणसचिवः सेन्द्रियः समनस्कः अविद्याकर्म पूर्वप्रज्ञापरिग्रहः पूर्वदेहं विहाय देहान्तरं प्रतिपद्यते इत्येतदवगतम्। इदानीम् अस्य अधिकरणस्य विचारः आरभ्यते। जीवः मुख्यप्राणसचिवः, मुख्यप्राणः सचिवः यस्य सः, सचिवः मन्त्री इत्यर्थः, सहकारी प्रकृते सचिवशब्दस्य मन्त्री इत्यर्थः। मुख्यप्राण एव सचिवः जीवस्य, मुख्यप्राण उपकृतः इत्यर्थः, मुख्यप्राणसहितः इति आमत्। न केवलं मुख्यप्राणसहितः, सेन्द्रियः समनस्कः, मनसः कश्चित् विशेषः अस्ति कृत्वा इन्द्रियापेक्षया पृथग्ग्रहणं, समनस्कः। अविद्या कर्म पूर्वप्रज्ञा परिग्रहः, अविद्या कर्म पूर्वप्रज्ञा, पूर्वप्रज्ञा इत्यनेन संस्कारः, वासना विवक्षिता। पूर्वानुभवजन्यसंस्कारः, सूक्ष्मरूपेण विद्यमाना पूर्वप्रज्ञा इत्युक्ते संस्कारः वासना। अविद्या कर्म पूर्वप्रज्ञा, एतत् सर्वं यस्य वर्तते तादृशः अविद्या कर्म पूर्वप्रज्ञा परिग्रहविशिष्टः, तेन परिगृहीतः, तेन सहितः इत्येव। पूर्वदेहं विहाय एतादृशो जीवः किं करोति? पूर्वदेहं विहाय देहान्तरं प्रतिपद्यते इत्येतद् अवगतम्। अथ एनम् एते प्राणा समायन्ति इत्येवमादिश्रुतिभ्यः, एवमादिश्रुतिभ्यः अथ एनम् एते प्राणाः अभिसमायन्ति इत्येवमादेः अन्यन्नवतरं कल्याणतरं रूपं कुरुते इत्येवमन्तात्। सम्यक् प्रकरण
अन्यन्नवतरं कल्याणतरं रूपं कुरुते इत्येवमन्तात् संसारप्रकरणस्थात् शब्दात् धर्माधर्मफलोपभोगसम्भवाच्च इति। नवतरं कल्याणतरं रूपं कुरुते इत्यनेन किं जातम्? इदानीं यादृशं स्वरूपं वर्तते तदपेक्षया मङ्गलतरं उत्कृष्टं रूपान्तरं नाम शरीरान्तरं प्राप्नोति इत्येवमन्तात् संसारप्रकरणस्थात् शब्दात् संसारस्वरूपनिरूपणपरं यत् प्रकरणं तत्रत्य वाक्येभ्यः इत्यर्थः। संसारप्रकरणम् इत्युक्ते संसारस्वरूपनिरूपणपरं प्रकरणं। तस्मिन् प्रकरणे विद्यमानानि वाक्यानि संसारप्रकरणस्थः शब्दः तेभ्यः शब्देभ्यः एवम् अवगम्यते। किमपि नास्ति, लोकान्तरे एतदपेक्षया उत्कृष्टं शरीरं लभ्यते इति ज्ञायते। धर्माधर्मफलभोगसम्भवाच्च अनया युक्त्या अपि इदम् अवगम्यते। यतः धर्मः विधीयन्ते, यागादयो विधीयन्ते, ततः तदनुष्ठानस्य तादृशं फलं श्रूयते, तच्च फलम् एतादृशे शरीरे भोक्तुं न शक्यते, तर्हि तद्भोगयोग्यं शरीरान्तरम् अवश्यमनेन प्राप्तव्यम् इति च ऊहितुं शक्यते इत्येवं ज्ञायते। एतत् सर्वं वस्तुस्थितिः। इदानीं तत्र चिन्तायाः विषयः उच्यते। सः किं देहबीजभूतैः भूतसूक्ष्मैः असम्परिष्वक्तः गच्छति आहोस्वित् सम्परिष्वक्तः इति चिन्त्यते। इदमेव इदानीम् अधिकरणे चिन्त्यते। सः जीवः यदा गच्छति स्वर्गादिलोकान्तरं गच्छति तदा देहबीजभूतैः भूतसूक्ष्मैः असम्परिष्वक्तः गच्छति आहोस्वित् सम्परिष्वक्तः इति चिन्त्यते। असम्परिष्वक्तः सम्परिष्वक्तः इति पदद्वयं। सम्परिष्वक्तः सहितः, असम्परिष्वक्तः असहितः इति। कैः? भूतसूक्ष्मैः। भूतसूक्ष्मशब्दस्य कोऽर्थः? सूक्ष्मभूतं भूतसूक्ष्मः इति पदद्वयं वर्तते। सिद्धान्तलेशङ्करेऽपि इदं पदमागतम्। सूक्ष्मभूतम् इत्यनेन सूक्ष्मशरीरमित्यर्थो न, सूक्ष्मशरीरमित्यर्थो न न पश्यन्तु, वदामि। सूक्ष्मभूतम् इत्यनेन अपञ्चीकृतानि भूतानि उच्यन्ते। सूक्ष्मभूतम् इति शब्दः यदि दृश्यते कुत्रचित्, अपञ्चीकृतानि भूतानि उच्यन्ते। तन्मात्रापरपर्यायानि अपञ्चीकृतानि भूतानि उच्यन्ते। भूतसूक्ष्मशब्दस्तु तत्परो न। भूतसूक्ष्मशब्दस्य अर्थः पञ्चीकृतानामेव पञ्चभूतानां लेशः, सूक्ष्मांशः इत्यर्थः। पञ्चीकृतानामेव भूतानाम्, इदं सम्यक् विलिख्य स्थापनीयम्, अन्यथा पुनः विस्मरणं भवति। पञ्चीकृतानामेव भूतानां, तत्रापि विशेषणं दातव्यं। शरीरान्तरारम्भकाणां, लोकान्तरं गत्वा शरीरान्तरम् आरब्धव्यं किल, तदपि पाञ्चभौतिकमेव। अपाञ्चभौतिकं किञ्चित् शरीरम् अस्माभिः नाङ्गीक्रियते, तर्हि पाञ्चभौतिकमेव किञ्चित् शरीरं लोकान्तरे आरब्धव्यमस्ति। तस्य शरीरस्य आरम्भकाणि यानि भूतानि भवन्ति तेषां सूक्ष्मं रूपं तदपि अत्र अस्माभिः सह आगच्छति इति अत्र निर्णीयते। एतावत्पर्यन्तं किं चिन्तितं? सूक्ष्मशरीरम् आगच्छति इति चिन्तितमस्ति। सूक्ष्मशरीरम् अस्ति, सूक्ष्मशरीरं तावन्मात्रं न, तत्र सूक्ष्मशरीरमध्ये अपञ्चीकृतानि भूतानि वर्तन्ते किल, वर्तन्ते वा न वर्तन्ते? न सूक्ष्मशरीरे एकादश इन्द्रियाणि पञ्चप्राणाः नास्ति मया अन्यथा उक्तम्। अपञ्चीकृतानि न वर्तन्ते, प्राणाः वर्तन्ते, इन्द्रियाणि वर्तन्ते, मनः वर्तते। एतावदेव सूक्ष्मशरीरे अविद्या काम कर्म च वर्तते, एतावदस्ति। कर्म अविद्या कामः कर्म इति पृथक् गणनं किमर्थं न क्रियते इत्युक्ते अन्तःकरणं गृहीतं चेत् तत्र विद्यमानं सर्वं वासनाः गृहीता एव इति कृत्वा सामान्यतः सूक्ष्मशरीरस्य स्वरूपं यदा वर्ण्यते तत्सर्वं नोच्यते। इदानीं सूक्ष्मशरीरं गच्छति इत्येतावन्मात्रेण इदं न लब्धं,
अत्र भूतानां कश्चन अंशः गच्छति इति तु न लब्धं किल तदिदानीम् अस्मिन् अधिकरणे निष्पाद्यते भूतानां कश्चित् अंशः पञ्चमहाभूतानां तत्रापि पञ्चीकृतानां पञ्चमहाभूतानां पञ्चीकरणात् परं पञ्चमहाभूतानां यत् स्वरूपं वर्तते तस्य कश्चित् सूक्ष्मांशः अनेन जीवेन सह गच्छति अत्र गच्छति इत्यत्र का युक्तिः काचन युक्तिरस्ति वा अथवा श्रुतिरस्ति वा इति विचारणीयं तदर्थम् अधिकरणम् आरभ्यते विषयः अवगतः खलु सः किं देहबीजभूतैः सूक्ष्मभूतैः देहबीजभूतैः इत्युक्ते लोकान्तरे यद् देहान्तरम् उत्पत्तव्यं तस्य बीजभूतैः कारणभूतैः तदारम्भकैः तदारम्भकैः भूतसूक्ष्मैः पञ्चीकृतभूतलेश पञ्चीकृतभूत अंशविशेषैः इत्यर्थः सः तैः असम्परिष्वक्तः गच्छति आहोस्वित् सम्परिष्वक्तः इति चिन्त्यते किं तावत् प्राप्तम् असम्परिष्वक्त इति किल सामान्ययुक्त्या विचार्यताम् असम्परिष्वक्तः गच्छति सम्परिष्वक्तो न गच्छति इत्येव प्राप्तं कुतः कारणोपादानवत् भूतोपादानस्य अश्रुतत्वात् यदि सम्परिष्वक्तः गच्छति इति वक्तव्यं तद् श्रुत्या उच्यते वा युक्त्या उच्यते वा श्रुत्या निर्णीयते वा युक्त्या निर्णीयते वा विचारणीयं श्रुत्या निर्णेतुं न शक्यते श्रुतिरेव नास्ति करणोपादानवत् भूतोपादानस्य अश्रुतत्वात् यः लोकान्तरं गच्छति जीवः सः स्वकीयानि करणानि आदाय गच्छति करणानि इत्युक्ते सूक्ष्मशरीरं तदादाय गच्छति इत्युक्तं सूक्ष्मशरीर अवयवानां मध्ये इदं न श्रुतं भूतसूक्ष्माः न परिगृहीताः तर्हि करणोपादानवत् भूतोपादानस्य अश्रुतत्वात् भूतानामपि सः ग्रहणं कृत्वा गच्छति इति तु न श्रुतं तर्हि श्रुत्या निर्णेतुं न शक्यते स एतास्तेजोमात्रा समभ्याददानः इति हि अत्र तेजोमात्रा शब्देन करणानाम् उपादानं संकीर्तयति वाक्यशेषे चक्षुरादिसंकीर्तना मध्ये सिद्धान्ती पृच्छेत् तथा नास्ति भोः अत्र श्रुतं वर्तते यः लोकान्तरगामी जीवः सः भूतान्यपि स्वीकृत्य गच्छति इति श्रुतं किल कुत्र श्रुतम् इत्युक्ते बृहदारण्यकवाक्यं स एतास्तेजोमात्रा समभ्याददानः इत्यस्ति तेजोमात्रा इति लभ्यते खलु तर्हि वाक्यं वर्तते तेजोमात्रा समभ्याददानः स्वीकुर्वन् इत्यर्थः स्वीकुर्वन् गच्छति इति वर्तते सत् एतास्तेजोमात्रा समभ्याददानः इति अस्ति गच्छति इति तर्हि अत्र न श्रुतमिति कथं भवता उच्यते तदा वदति पूर्वपक्षी वदति तेजोमात्रा शब्देन करणानाम् उपादानमेव संकीर्तयति वाक्यशेषे चक्षुरादिकीर्तनात् वाक्यशेषः आलोचनीयः वाक्यशेषे चक्षुरादीनां परिग्रहो वर्तते तस्मात् तस्यैव कीर्तनाय इदम् उक्तं तस्यैव स्तुत्यर्थम् उक्तं तत्र तात्पर्यं नास्ति इति वदति वाक्यशेषे चक्षुरादिसङ्कीर्तना चक्षुरादीनामेव अग्रे ग्रहणं वर्तते इति कृत्वा तदेव अत्र शब्दान्तरेण तेजोमात्रा इति शब्देन उच्यते अत्र भूतपरत्वं तस्य शब्दस्य नास्ति इति नैवं भूतमात्रोपादानसङ्कीर्तनमस्ति भूतमात्राणां साक्षादेव ग्रहणं न क्वापि सङ्कीर्तितमस्ति इति अत्र तु यद् उदाहृतं वाक्यं तद् इन्द्रियपरम् इति प्रदर्शयिष्यते अस्य वाक्यस्य विषये इतोपि चर्चा भवति तदा पश्यामः एवं भूतमात्राणां ग्रहणं कुत्रापि न सङ्कीर्तितमस्ति अपि च तस्मात् किं जातं श्रुतिमादाय निर्णयः कर्तुं न शक्यते भूतमात्रां स्वीकृत्य सः गच्छति इति श्रुतिमादाय अस्माभिः निरूपयितुं न शक्यते अस्तु युक्तिमादाय निरूपयितुं शक्यते वा इत्युक्ते तदपि न शक्यते इति उच्यते अग्रे सुलभाश्च सर्वत्र भूतमात्राः यत्रैव देहः आरब्धव्यः तत्रैव सन्ति किमर्थमितः आदाय गन्तव्यम् एवं खलु यत्र देशान्तरं गच्छति जलम् आदाय गच्छति वा कोऽपि तत्र जलं लभ्यते अत्र किमर्थम् इतः नीत्वा गन्तव्यं
तर्हि सुलभाश्च सर्वत्र भूतमात्राः यत्र अनेन देहः देहान्तरम् आरब्धव्यं तत्रापि सुलभाः लभ्यन्ते इति स्थिते युक्त्या अपि इदं निर्णेतुं न शक्यते। ततश्च तासां नयनं निष्प्रयोजनं भूतमात्राणां नयने किमपि प्रयोजनं नास्ति तस्मात् असम्परिष्वक्तो याति इति लभ्यते। असम्परिष्वक्त एव गच्छति। एवं प्राप्ते पठत्याचार्यः तदन्तरप्रतिपत्तौ रंहति सम्परिष्वक्तः। सूत्रार्थः उच्यते तदन्तरप्रतिपत्तौ शरीरान्तरप्रतिपत्तौ एतत् स्थूलशरीरं परित्यज्य त्यक्त्वा शरीरान्तरस्य स्वीकारकाले तदन्तरप्रतिपत्तौ उद्देश्यं तदुद्दिश्य सप्तमी तदन्तरप्रतिपत्त्यर्थं यदा गच्छति तत्र योजनीयं तदन्तरप्रतिपत्तिम् उद्दिश्य शरीरान्तरप्रतिपत्तिम् उद्दिश्य यदा अयं गच्छति तदा देहान्तरप्रतिपत्तौ देहबीजभूतसूक्ष्मैः सम्परिष्वक्तः रंहति। तदन्तरप्रतिपत्त्यर्थं यदा रंहति नाम गच्छति इत्यर्थं। रंहति इत्यस्य गच्छति इत्यर्थं। तदन्तरप्रतिपत्त्यर्थं यदा अयं रंहति तदा कथं रंहति? देहबीजभूतसूक्ष्मैः देहान्तरस्य बीजभूतैः भूतसूक्ष्मैः सम्परिष्वक्त एव रंहति गच्छति इत्यवगन्तव्यं। कुतः? प्रश्ननिरूपणाभ्याम्। तथा हि प्रश्ननिरूपणाभ्याम् इति अस्ति। निरूपणशब्देन प्रतिवचनम् उच्यते। प्रश्नप्रतिवचनाभ्याम् इत्यर्थः। छान्दोग्ये पञ्चमाध्याये पञ्चाग्निविद्यानामकस्य उपासनविशेषस्य निरूपणं भवति, उपदेशः अस्ति। तस्मिन् सन्दर्भे प्रश्ननिरूपणाभ्यां कश्चित् किञ्चित् पृच्छति, कश्चित् तस्य उत्तरं ददाति इत्येवं प्रश्ननिरूपणाभ्याम् अयं विषयः स्पष्टीभवति। किं स्पष्टीभवति इत्युक्ते इतः भूतसूक्ष्मैः सह एव सम्परिष्वक्त एव सः गच्छति इति स्पष्टीभवति। वेत्थ यथा पञ्चम्यामाहुता वापः पुरुषवचसो भवन्ति इति प्रश्नः। अयं प्रश्नः इत्यनेन वेत्थ यथा पञ्चम्यामाहुतौ आपः पुरुषवचसो भवन्ति इति। निरूपणं च प्रतिवचनं। निरूपणं शब्देन प्रतिवचनमुच्यते। वदामि अर्थं वदामि। निरूपणं च प्रतिवचनं द्युपर्जन्य पृथिवी पुरुष योषित्सु पञ्चसु अग्निषु श्रद्धा सोम वृष्ट्यन्न रेतोरूपाः पञ्च आहुतिः दर्शयित्वा इति तु पञ्चम्याम् आहुतौ आपः पुरुषवचसो भवन्ति तस्मात् अद्भिः परिवेष्टितो जीवो रंहति व्रजति इति गम्यते। अत्र अस्य विवरणं विस्तरेण कर्तव्यं। तदुपासनस्य स्वरूपं निरूपणीयं, सर्वं वक्तव्यं। ततः पूर्वम् अपेक्षितं अंशं केवलं वदामि इदानीं। तावता अद्य समापयामि। अनया का युक्तिरुक्ता, कथम् अपेक्षितांशः रंहति इति निर्णयः कथं कृतः? अत्यन्तं सूक्ष्मः विषयः। इत्युक्ते एवं श्रुतौ स्पष्टतया उक्तमिति न। भूतसूक्ष्मम् आदाय गच्छति इति तु साक्षात् श्रुतिरेव नास्ति, स्पष्टतया नोक्तं। परन्तु अत्रापि सूचकं वर्तते इत्येव। कथं सूचकं वर्तते इत्युक्ते पञ्चाग्निविद्या इति काचन उपासना। तत्र उपासनायां किञ्चित् किं कुत्र चिन्त्यते इत्यादिकं वक्तव्यम्। अङ्गं न। उपासनायां स्वरूपं यदा निरूपितं तदानीं वेत्थ यथा पञ्चम्याम् आहुतौ आपः पुरुषवचसो भवन्ति। आपः पञ्चम्याम् आहुतौ पुरुषवचसो भवन्ति इति त्वं जानासि किम् इति प्रश्नः। पञ्चम्याम् आहुतौ आपः पुरुषवचसो भवन्ति। इदं काल्पनिकभाषया उक्तमस्ति। आपः इति शब्देन लाक्षणिकशब्दः अयं लाक्षणिकशब्दप्रयुक्तः। आपः इत्यनेन होमद्रव्यम् उच्यते। कश्चित् लोकान्तरप्राप्त्यर्थं होमं करोति इति मन्यतां। होमं वा यागं वा किञ्चित् करोति, आहुतिं ददाति। तत्र आहुतौ यद्द्रव्यम् अस्य इदानीम् एका आहुतिः त्वया समर्प्यते। इतः परम् अस्यैव द्रव्यस्य त्वया हूयमानस्य द्रव्यस्य
इतः परं पञ्चविधाः आहुतयः भवन्ति। इदानीम् इतः परमपि आहुतयः वर्तन्ते। कल्पनं भोः, कल्पनमेव, कल्पनं कृत्वा कथं कल्पनस्य उपसंहारः इत्युक्ते अस्य पञ्चविधाः आहुतयः भवन्ति। तथा पञ्चम्याम् आहुतौ इदमेव त्वया यत् त्यक्तं वस्तु तत् पुरुषवचसो भवन्ति। ताः आपः पुरुषवचसो भवन्ति इत्युक्तम्। पुरुषवचसः इत्यस्य अर्थः पुरुषः वचः यासां ताः पुरुषवचसः आपः पुरुष इति व्यवहर्तुं योग्यम् इत्यर्थः। सारं वदामि, कथामनन्तरं वदामि। अयम् इदानीम् आहुतिं ददाति, कर्म करोति, अनन्तरं लोकान्तरं गच्छति, लोकान्तरं गत्वा पुनः आगच्छति, लोकान्तरे सुखम् अनुभूय आगच्छति, आगत्य पर्जन्येन सम्बन्धो भवति, अनेन सम्बन्धो भवति, तेन सम्बन्धो भवति, बहु वर्तते मध्ये, बहुविधाः परिणामाः अस्य भवन्ति। अस्य जीवस्य इत्युक्ते तदीयशरीरस्य स्थूलशरीरं तत्र त्यजति, यत् कल्याणतरं रूपं प्राप्तं तेन तत् शरीरं तत्रैव लोकान्तरे त्यक्त्वा इदानीं प्रत्यागच्छति इति वक्तव्यं। प्रत्यागमनकाले तस्य पर्जन्येन सम्बन्धो भवति आदौ, पर्जन्यः मेघः, एवं वर्णनं वर्तते। तद्विषये तात्पर्यं किमिति पर्यालोचनमपि अस्ति अधिकरणविशेषे अग्रे। पर्जन्यो भवति, आकाशो भवति, मेघो भवति इत्यादिकमस्ति, कोऽर्थः अस्य इति तत्रैव वक्ष्यते अग्रे। अस्तु, कश्चित् सम्बन्धो भवति इति उच्यताम् इदानीं ज्ञायताम्। पर्जन्येन सम्बन्धो भवति, अनन्तरं भूमौ सम्बन्धो भवति, अनन्तरं पुरुषेण सम्बन्धो भवति, अनन्तरं स्त्रियां सम्बन्धो भवति, अनन्तरं स्थूलशरीरं गृहीत्वा आगच्छति। अवगम्यते खलु? एतत् सर्वम् इदम् अयं क्रमः यः वर्तते लोकान्तरं गतस्य तत्र त्यक्तशरीरस्य पुनः केनचित् क्रमेण इहैव प्रत्यागमनम् आवश्यकम्। इह प्रत्यागमनस्य कश्चित् क्रमः श्रुतौ वर्ण्यते। तत्र अन्ततो गत्वा भूमौ सम्बन्धः, अनन्तरं पुरुषे सम्बन्धः, अनन्तरं रेतसि सम्बन्धः, तत्र स्त्रियां प्रवेशः, गर्भो भूत्वा शरीररूपेण बहिरागमनम्। एतावत्पर्यन्तं पुनः अस्मै लोकाय कर्मणि इत्यस्ति, अस्मिन्नेव लोके पुनरागच्छति इति वर्तते खलु। एतावत्पर्यन्तं 5 सोपानानि उक्तानि इति। अतः पञ्चम्याम् आहुतौ आपः पुरुषवचसो भवन्ति। आहुतौ इत्यस्य कोऽर्थः इत्युक्ते इदम् एकैकेन पदार्थेन सह अस्य जीवस्य सम्बन्धः, एकैकः परिणामः यः उच्यते, विलोकप्राप्तिः, अनन्तरं पर्जन्यप्राप्तिः, भूमौ प्राप्तिः, पृथिव्यां प्राप्तिः, पुरुषे प्राप्तिः, स्त्रियां प्राप्तिः, इमाः प्राप्तयः आहुतित्वेन कल्प्यन्ते। कल्पनं, चिन्तनम्, उपासनार्थम् एतत् सर्वं होमद्रव्यम् इति। तत्र प्राप्तौ किञ्चित् कल्पनं, कुत्र कल्प्यते इति अहम् अनन्तरं वदामि। सारांशः एतावदेव। अत्र त्यक्तं होमद्रव्यं, तत् होमद्रव्यम् इत्यनेन पञ्चीकृतं भूतसूक्ष्मम् उच्यते। एतत् सर्वं बहु लक्षणया वक्तव्यं। सा लक्षणा कथं स्वीकर्तव्या, लक्षणा तात्पर्यग्राहकं किम्, इदं सर्वं विचारणीयमेव। विचारं कृत्वा निर्णयः कः जायते इति इदानीं प्रथमतः वदामि, अन्यथा विचारः कर्तुमेव न शक्यते। आपः इति शब्दः अस्ति किल, तस्य शब्दस्य अन्ततो गत्वा लक्षणया इदानीं होमद्रव्यमिति तु साक्षात् तदपि साक्षात् अर्थो न, अन्ततो गत्वा लक्षणया लक्षितलक्षणा इति स्वीक्रियताम्। तात्पर्यार्थः कः लभ्यते, भूतसूक्ष्मम् इति, पञ्चीकृतभूतसूक्ष्मम्। इदमेव भूतसूक्ष्मम् अन्ततो गत्वा स्त्रियां प्रविश्य यदा बहिरागच्छति तदानीं पुरुषशब्देन, मनुष्यः इति शब्देन, पुरुष इति मनुष्यः इत्यर्थे, मनुष्य इति शब्देन व्यपदेष्टुं योग्यं शरीरं प्राप्नोति इति लभ्यते। इदमेव भूतसूक्ष्मम् इदानीं लोकान्तरं गत्वा तत्रापि शरीरान्तरम् आरभते इति लभ्यते। ततः मार्गेपि अस्य सम्बन्धो वर्तते। अत्रापि आगत्य
तदेव भूतसूक्ष्मम् अत्र पुरुषशब्देन व्यवहर्तुं योग्यं किञ्चित् स्वरूपं स्वीकरोति इति अन्ततो गत्वा अस्य वाक्यस्य तात्पर्यपर्यवसानं कर्तव्यं। कश्चन श्रमः अस्ति, परन्तु इदमेव विचार्यते। यदि एवं स्यात् तर्हि किं भवति? इमाः आपः पुरुषवचसो भवन्ति इत्युक्तं किल? आपः पुरुषवचसो भवन्ति इत्युक्ते आपः इति शब्देन अत्र किं ग्राह्यं? भूतसूक्ष्माणां ग्रहणं कर्तव्यम् इति। इदमेव यदि पश्चात् तत्र सः लोकान्तरं गत्वा प्रत्यागत्य पुरुषे प्रविश्य स्त्रियां प्रविश्य यदा मनुष्याकारेण जन्म प्राप्नोति तदा इदमेव भूतसूक्ष्मं पुरुषशब्दव्यवहारयोग्यं किञ्चित् भविष्यति इति यदा उच्यते, मध्ये अनेन सह सम्बन्धः अपेक्षते खलु। मध्ये सम्बन्धो नष्टश्चेत् जीवेन सह सम्बन्धो वक्तव्यः। अस्यैव जीवस्य शरीरान्तरप्राप्तौ इदमेव सहकारी, इदमेव बीजम् अनेन सह गतं यत् भूतसूक्ष्मं तदेव तस्य यत्र कुत्रचित् शरीरान्तर आरम्भकम् इति निर्णीयते। यत्र कुत्रचित् सः गच्छति पुनरप्यागच्छति तदा शरीरान्तरारम्भकम् इति ज्ञायते। शरीरान्तरारम्भकम् इति ज्ञायते। तर्हि शरीरान्तरारम्भाय अपेक्षितमपि द्रव्यम् अत्यन्तं सूक्ष्मांशः, तस्य सूक्ष्मांशः अनेन सह गच्छति इति श्रुत्या निर्णीयते, श्रुतार्थापत्या निर्णीयते इत्येव। कापि युक्तिः अस्मिन् विषये नास्ति, युक्तेः स्पर्शे एव नास्ति। यथा एवं गन्तव्यमेव इत्यत्र कापि युक्तिर्न वक्तुं शक्यते। एतादृशश्रुतार्थापत्या इदं निर्णीयते इति समर्थनीयम्। इयं श्रुतार्थापत्तिः सम्यक् प्रवर्तते वा इत्यपि परिचिन्तनीयं। तत् करिष्यामः, परन्तु निर्णेतव्यस्तु अंशः इमे। एतं निर्णयाय इदानीम् अधिकरणम् आरभ्यते इत्येव। तस्मात् अद्भिपरिवेष्टितो जीवो रंहति व्रजति इति गम्यते। अद्भिपरिवेष्टितः इत्यस्य अर्थः सूक्ष्मं भूतसूक्ष्मैः परिवेष्टितः जीवः रंहति गच्छति, ततः शरीरान्तरं लभ्यते, तदेव भूतसूक्ष्मम्। अत्राप्यागत्य पुनः प्रत्यागत्य पञ्चम्याम् आहुतौ, पञ्चम्याम् आहुतौ इत्यस्य स्त्रियां प्रवेशकाले इत्यर्थः। पञ्चम्याम् आहुतौ इत्यर्थम् उपासनार्थं कल्पनम्। आहुतिः कापि नास्ति, सा तत्र अग्नित्वेन होमाधारत्वेन आहुतित्वेन होमद्रव्यत्वेन सर्वं परिकल्पनं वर्तते। एतद् उपासनार्थम् उक्तं। तदन्यथानुपत्या इदमपि लभ्यते इति एवं निरूपणं कर्तव्यम्। किं भो, केनापि किमपि प्रष्टुम् आरब्धम्? गौरवम् इति कोऽर्थः? श्रुतार्थापत्तिस्तु प्रवर्तते चेत् गौरवम् इति नास्ति। उपपत्तिं विना शक्यते, उपपत्तिं विना अवश्यं शक्यते। उपपत्तिं विना इत्यस्य अर्थः कः? उपपत्तिविरोधं विना इत्यर्थः। उपपत्तिविरोधो वर्तते चेत् कल्पयितुं न शक्यते। अत्र उपपत्तिविरोधः कोऽपि नास्ति। उपपत्तिः विरुद्धा न भवेत् तावदेव खलु। इदानीं किं जातम्? इदं श्रुत्यैकवेद्यम् इति जातं तावदेव। अयं प्रयोजनं शरीरान्तरारम्भः। कथं? किमर्थं नाम इदानीं भवद्भिः उक्तं खलु, तत्र तत्र विद्यमानानि भूतानि आदाय शरीरान्तरनिर्माणं सम्भवति। तत् सम्भवति, तत् लाघवयुक्तिमात्रं। लाघवयुक्तिः अत्र कार्यं न करोति। अन्यथा पश्यन्तु, अन्यदपि अहं पृच्छामि। इन्द्रियाण्यादाय गच्छति इति किमर्थं? भवदीया उपपत्तिः यदि इतोपि अग्रे नीयते तर्हि इन्द्रियाण्यादाय गच्छति इति किमर्थम्? इन्द्रियाणां नूतनानाम् उत्पत्तिर्भवतु। प्राणान् आदाय गच्छति इति किमर्थं? तत्रैव उत्पत्तिर्भवतु। लाघवेन तत्र संस्काराः तत्रैव तिष्ठन्ति, तदेव
किं प्रकृतः अप्रकृतः न तत् पश्यतु नैयायिकानां यादृशं कल्पनं तद्वत् क्रियतां लाघवेन ते किं कल्पयन्ति मनः गच्छति समाप्तं मनः गच्छति कश्चित् भवतां किं संस्काराणां सर्वेषां प्रतिनिधित्वेन कश्चित् पदार्थः भवेत् तावदेव अन्येषां सर्वेषां नावश्यकं स्यात् गमनं तर्हि इन्द्रियाणां गमनम् अस्ति प्राणस्य सर्वत्र तत्र केवलया युक्त्या निर्णेतुं न शक्यते तत्रापि केवलयुक्तिर्नास्ति इति ज्ञातव्यम् इन्द्रियाणाम् इतः गमनं वा अनेन सह गमनं वा अथवा तत्रैव नूतनस्य इन्द्रियस्य लाभो वा यथा स्थूलशरीरं नूतनं लभ्यते खलु स्थूलशरीरं न नीयते अनेन किमर्थं न नीयते स्थूलशरीरान्तरम् उत्पद्यते इति तुल्यन्यायेन इन्द्रियाणामपि नयनं मास्तु प्राणस्यापि मास्तु इति किल लाघवेन चिन्तनीयमासीत् तत् किमर्थं न चिन्तितं श्रुतिरस्ति इति कृत्वैव अत्र एवं गच्छति इति कथने विरोधः कोऽपि नास्ति गच्छति इति कथने कोऽपि विरोधो वर्तते एव तत्र चक्षुषा दृश्येत एवम् आपादयितुं न शक्यते सूक्ष्मत्वादेव सूक्ष्मत्व यदि भूतसूक्ष्ममादाय गच्छति किमर्थम् अन्यैः न दृश्यते रूपं नास्ति तत्र सूक्ष्मत्वादेव न दृश्यते एवञ्च प्रत्यक्षादिविरोधो नास्ति तावदेव अतः सूक्ष्मशरीरघटकतया एतावन्तः पदार्थाः अनेन सह गच्छति इति कथने लौकिकी युक्तिः कापि नास्ति श्रुतिरस्ति तावदेव तर्हि यथा श्रुति प्रतिपत्तव्यम् एतादृशविषये अस्माभिः स्वकीययुक्त्या अस्मिन् विषये किमपि कल्पयितुं न शक्यते अयं कथं गच्छति इति का युक्तिरस्ति गच्छति इति कथञ्चित् युक्त्या साधयितुं शक्यते यतः अत्र तस्य पुण्यफलं न भोक्तुं शक्यते इति अतः केवला युक्तिः अत्र सर्वत्र कल्पयितुं न शक्यते न सम्भवति विरोधो वर्तते वा इत्युक्ते विरोधश्च नास्ति इन्द्रियाणां विषये लाघवम् उपकरोति एकत्वस्वीकारे लाघवम् अस्ति इन्द्रियाणि एकानि एव भवता एकविधं लाघवम् उच्यते मया अन्यविधं गौरवं वक्तुं शक्यते किं गौरवम् इत्युक्ते गच्छति इति कल्पने गौरवमस्ति गच्छति इति कल्पने गौरवं भवति किल अनेन सर्वं स्वीकृत्य गन्तव्यं चेत् तदेव गौरवम् इदानीं मया उदाहरणम् उक्तं खलु लौकिकन्यायः कश्चित् देशान्तरं गच्छन् जलमपि आदाय प्रतिष्ठते किमर्थं भो जलमादाय गच्छति भवान् तत्र नोपलभ्यते वा न मया सह नीयते चेत् क्लेशो नास्ति खलु तत्र न अन्वेष्टव्यम् इत्युक्ते तं प्रति भवान् किं ब्रूयात् तत्र जलं न अन्वेष्टव्यं मया इतः नीयते चेत् तर्हि तं प्रति यद् वक्तव्यं तदेव गौरवम् एवञ्च तत्र गच्छति तत् स्वीकृत्य गच्छति इति कल्पने गौरवं वा तत्रैव नूतनम् उत्पद्यताम् इति कल्पने गौरवं वा इत्युक्ते समानं जातम् अतः अस्मिन् विषये युक्तिः न प्रवर्तते अतः श्रुतिरस्ति इत्येव श्रुतौ तु गमनागमनं यदा निरूप्यते तदानीं तत्र एतत् सर्वम् आदाय गच्छति इति वर्तते तद्वदेव भूतसूक्ष्मम् आदाय गच्छति इति तु साक्षात् श्रुतिर्यद्यपि नास्ति तथापि अर्थात् लभ्यते इति ज्ञायते तत् अर्थात् लभ्यते वा अर्थापत्तिः प्रवर्तते वा न वा इति पुनः परीक्षणीयमेव तदर्थम् इदम् अधिकरणम् अस्तु अत्र समापयामि